कार्यक्रमस्य अग्रे सारणं क्रियते सम्प्रति। अत्र अस्माकं समक्षं प्रस्तुताः सन्ति मुख्यातिथिमहाभागाः डॉक्टर बृहस्पतिमिश्रमहाभागाः। अहं तान् समनुरुन्धे यत् कृपया अत्र आगत्य स्वकीयम् आशीर्वादान् प्रयच्छन्तु इति सादरम्। ओम यतो यतः समीहसे ततो नो अभयं कुरु शन्न कुरु प्रजाभ्यो अभयं नः पशुभ्यः। ओम यां मेधां देवगणाः पितरश्च उपासते तया मामद्य मेधयाग्ने मेधाविनं कुरु। ओम यो भूतं च भव्यं च सर्वं यश्चादितिष्ठति स्वर्यस्य च केवलं तस्मै ज्येष्ठ्याय ब्रह्मणे नमः। ओम शान्तिः शान्तिः शान्तिः। श्रद्धेयाः अस्य कार्यक्रमस्य संरक्षकाः यशस्विनः कुलपतयः माननीयः प्रोफेसर टंकेश कुमार महोदयाः तथा च अस्य कार्यक्रमस्य अध्यक्षरूपेण उपस्थिताः तथा च संस्कृत विभागस्य अध्यक्षाः। अहं पूर्वं महोदयं जानामि, महोदय न जानामि, जानाति वा न जानाति, प्रोफेसर रणवीर सिंह महोदयाः जी महोदयाः, अहं भवतः यदा भवन्तः कुरुक्षेत्रे आसन् तदा अहं भवतः सह भीम सिंह इत्यादि तदा भवन्ति स्म। तदा पुनः सः राजेन्द्र महोदयः भवति स्म। तदा भवद्भिः सह मिलितवान् जी। महोदयः पुनः पुण्येन जी सादरं प्रणिततयः जी। अन्यच्च अस्य संयोजकाः डॉक्टर विपिन झा महाभागाः। अहं सर्वप्रथमं कृतज्ञतां समर्पयामि यत् भवन्तः सर्वे मम कृते एतम् अवसरं कल्पितवन्तः यत् अहं शोध विषये या एका अद्यत्वे तु एषः नवीनतमः विषयः अस्ति। यतोहि यथा अत्र राष्ट्रिय शिक्षानीति आगता अस्ति तत्र सर्वप्रथमम् एतदेव अस्ति यत् अस्माकं शोधः कथम् उन्नततरः भवेत् और वास्तविकता अपि अस्ति यत् आभारते अध्ययनं सर्वप्रथमम् अस्ति। अन्यच्च विदेशेषु अपि अस्माकं विद्वांसः सर्वप्रथमः सन्ति। पुनरपि अस्माकं नाम्नाः शोधविषयाः न भवन्ति। अस्माकं नाम्ना येऽपि विषयाः सन्ति ते अन्येभ्यः, यतोहि अस्माकं तत्र मौलिकत्वम् अत्र भारते स्थित्वा न भवति। वयं मौलिकानि कार्याणि कुर्वन्तः भवामः। हम लोग मौलिक कार्य करते हैं किंतु विदेश में जाके करते हैं, जिससे उसका श्रेय जो है वहाँ के स्थानीय जो विद्वान है उनको मिल जाता है, क्योंकि हम असिस्टेंट ही रहेंगे वहाँ। तो यहाँ पर ये विषय जो है बहुत पहले से था, जिसको एक प्रकार से हम लोगों ने वैसा बोला मेधा पलायन, और कुछ लोगों ने तो इसको वो क्या बोलते हैं अंग्रेजी में एक बहुत ही अजीब सा शब्द है कि जैसे मेधा को गड्ढे में डाल देना। क्या अंग्रेजी होती है जी उसकी? कुछ है, कुछ जो है ड्रेनिंग करके बोलते हैं जी। ड्रेनेज जी, मतलब वो जो है यहाँ से निकल गया, अब वो कहाँ गया हमें उससे मतलब नहीं है, बस हमारी तरफ से तो प्रवाहित हो गया, बह गया। वो तो खैर हम नहीं कहते, क्योंकि विश्व जो हम बोलते हैं भाई ये विश्व जो है हमारा कुटुंब है, तब तो चलो कहीं ना कहीं उसका उपयोग हो रहा है, किंतु फिर भी उसको वो प्रधानत्वं न प्राप्तं भवति। तो एषः विषयः अस्ति। अतः अत्र राष्ट्रियशिक्षानीतौ एषः सर्वप्रथमत्वेन आगतः विषयः यत् शोधविषये तु महत् अवधानं भवेत्। अतः पुनः पूर्वं भवति स्म यत् जनः पञ्जीकरणं करोति स्म, अलं पुनः तदनन्तरं सः शोधकार्यम् एकं पुस्तकं लिखति स्म वा लेखयति स्म। एतदपि वयं न गोपयितुं शक्नुमः, यस्य अन्यस्मात् लेखयति और उपाधिं प्राप्नोति स्म। और तत्र
तत्रापि एवं भवति स्म। लम्त एकः ग्रन्थः स्वीकृतः, द्वितीयः ग्रन्थः स्वीकृतः, सरलतमः विषयः, तुलनात्मकं कृतं, काव्यशास्त्रीयम् अध्ययनं कृतम्, अत्र एतदस्ति तत्र एतदस्ति। शिशुपालवधस्य किमुच्यते अन्येन काव्येन सह तस्य ये बुद्धचरितेन सह, बुद्धचरितस्य रघुवंशेन सह एवं समाना पद्धतयः, किमपि न केवलं श्लोकपरिवर्तनं भवति, अन्यत् सिद्धान्ताः समानाः। तत्र एतत् काव्यतत्त्वं, तत्र एतत् काव्यतत्त्वं। तो तेन नूतनत्वं न भवति स्म। अतः अधुना एषद् शोधस्य विषये महती चर्चा, और एतस्मिन् विषये विपिन झा महोदयस्य तु अहं धन्यवादं वक्तुम् इच्छामि, यत् महोदय एतम् उत्तमं विषयम् अत्र उपस्थापितवान्। पुनश्च विभागाध्यक्ष महोदयाः एतस्य स्वीकृतिं कृत्वा अग्रे सारणम् अधुना अनुवर्तनं क्रियान्वयनं च क्रियमाणम् अस्ति। तो बहु उत्तमः विषयः, यत् शोधः कथम् उन्नततरः भवेत्। तत्र बहव्यः समस्याः भवन्ति, तत्र भवद्भिः 10-12 विषयाः लिखिताः यत्र चर्चा भवितुम् अर्हन्ति। तथा च अस्मिन्नेव अत्र संबोधने शोधवाचिका दीपिका दीक्षिता आसीत्, तस्यापि तत्र बहु मनोरमं शोधपत्रम् आसीत्। केवलम् एकं खेदवहम् आसीत्, हिन्दी भाषायाम् आसीत्। तद् किञ्चित् भवती संस्कृतस्य अस्ति, संस्कृत संस्थाने एव अद्यत्वे केन्द्रीय विश्वविद्यालये तत्र शोधकार्यं कृतवती। अतः संस्कृतं सर्वप्रथमं स्थापनीय है ना। हिंदी भाषा सम्यक अस्ति, भाई समझाने के लिए थोड़ा बहुत संस्कृत हिंदी बोल देनी है, वो भी नमक जितनी ही रहे कि स्वाद बना रहे, उससे ज्यादा ना हो। उससे ज्यादा होने से फिर बहुत कुछ कटुत्व हो जाता है ना। तो अतः संस्कृतं यदि वयं संस्कृत छात्राः स्म, संस्कृतस्य एव वयं ते यदि कार्यं कृतवन्तः चेत् संस्कृतेन अधिकतरं कार्यं करणीयम्। उत्तमः विषयः आसीत्। मनोवैज्ञानिक क्षेत्रे भवत्या महान् प्रयत्नः कृतः। तत्र के वैदेशिकाः विद्वांसः किं किम् अवोचन्, एतत् सर्वम् उत्तमं। किन्तु पुनरपि यदि मनसः विषये किञ्चित् चिन्तनीयं चेत् शिवसङ्कल्पसूक्तम् अवश्यं द्रष्टव्यम्। अतः जी, यदि मनसः क्षेत्रे वैदेशिकाः किमपि कुर्युः कृतवन्तः, सत्यमेव तेषां काचित् एका विशेषता अस्ति, तेषाम् अभिलेखः उत्तमः भवति, अस्माकं सूत्रवत् भवति, और तेषां व्याख्यानं अधिकं भवति। अतः तद् किञ्चित् अस्माकम् एवं सरलं प्रतिभाति। किन्तु शिवसङ्कल्पसूक्ते यावत् अस्ति, अहं न चिन्तयामि ततो बहिः किमपि भवितुम् अर्हति। यतोहि मनसः शक्तयः यावत्यः सन्ति, भाई मनसः अवसादः के सन्ति, मनसः के अधोगमनानि सन्ति, तत्तु सर्वे जानन्ति। किन्तु तत्र अस्माकं वेदः तु वदति, अस्माकं मनसि 4 वेदाः सन्ति, पश्यन्तु। और सत्यमेव वयं यदा पश्यामः, और एतस्य स्थितिं तो कश्चिन् कदा जानाति, यदा कश्चन वातुयोगी भवति अथवा कश्चन विक्षिप्तः भवति। विक्षिप्ते सति तस्य मनसि गतजन्मनः विगतजन्मनः न जाने कस्य जन्मनः ज्ञानं भवति, तद् उद्भूतं भवति। वयं तदा पश्यामः आत्मा समागता वा, किं किं समागतम् इति अंधविश्वासेन। किन्तु वास्तविकतायां तु तत्र यतोहि सूक्ष्मशरीरं तु एतेन भौतिकशरीरेण सह आगतं भवति। तो तेन कारणेन तत्र तस्य ज्ञानं तथा दृश्यते, अरे एष कुतः पठितवान्। केचन तु उन्मत्ताः अपठिताः अपि न जाने कथं कथं किं ज्ञानं बण्टयन्ति, केवलं तेनैव, यतोहि मनसि सर्वं स्थितं भवति और सूक्ष्म शरीर द्वारा तद् भौतिक शरीरेण संयुक्तं भवति। वयं यदा तत्र एवं उन्मत्तः न भवामः, तदा अस्माकं मनः एतद् बुद्धिः तं बाधते। विक्षिप्ते सति तस्य बुद्धिः तत्र बाधको न भवति, और यौगिक अवस्थायां बुद्धिः साहिका भवति। तो अतः विक्षिप्तः भवति सः अनर्गलं प्रलपति, और यः योगी भवति सः विद्वत्तापूर्णं प्रलपति। अन्तरं तावानेव। किन्तु एतेन एषः सिद्धान्तः तु सिद्ध्यति, यत् मनसि सर्वाणि ज्ञानानि गतजन्मनः विगतजन्मनः सर्वं यत्किञ्चित् अस्ति तत् सर्वं स्थितं भवति। तत्र गीतायाम् अस्ति एकः श्लोकः, श्रीकृष्णः वदति, बहूनि मे व्यतीतानि जन्मानि चार्जुनः, तान्यं वेत्थ सर्वाणि न त्वं वेत्थ परन्तपः। अर्थात् अहं योगी अस्मि, भवतः अपि जीवनं बहु व्यतीतं, बहूनि व्यतीतानि मम अपि, किन्तु अहं जानामि भवान् न जानाति, अलम् एतावदेव अन्तरम् अस्ति। तो मनसः शक्तयः कः सन्ति, ताः सर्वाः तु तत्र अस्माकं अच्छा। पुनश्च आयुर्वेद क्षेत्रमपि किञ्चित् द्रष्टव्यम्। अग्रे यदि अहं भवतीं निवेदयामि, अग्रे भवती यदा एवं मनसः विषये यदि किञ्चित् लिखति चेत् यत् प्राचीनं तत्त्वम् अस्ति, तुलनात्मकम् आवश्यकं, किन्तु तेषाम् एव अस्ति, अस्माकं नास्ति इति खेदवहं भवति।
भवति। अस्तु, किन्तु उत्तमः परिश्रमः आसीत्। अन्यच्च महिलानां विषये यत् यत् जायमानम् अस्ति, यद्यत् अग्रे भवेत्, कर्तव्यता, उद्देश्यं, अन्यत् तेषां दायित्वम्, एतत् सर्वं भवत्या बहु उत्तमतया वर्णितं। बहुशः भवत्या कृते धन्यवादः। प्रयत्नः महान्, और पुनः भवती तत्र एतद् पीपीटी द्वारा एतत् सर्वं प्रस्तुतवान्, तद् मनोरञ्जकमपि आसीत्। नो चेत् जाड्यं भवति, यथा अहम् अधुना वदामि तो केषाञ्चित् जाड्यं भवति, किन्तु मम कृते कालः कश्चन न्यूनः आसीत्, क्षम्यतां। नो चेत् मयापि एवमेव यथा एषा निर्मितवती तथा करणीयम् आसीत्, सत्यमेव। अस्तु, तो एषः विषयः यत् अस्माकं शोधक्षेत्रे किं किं भवति, किं किं भवितुम् अर्हति इति विषयः अस्ति। शोधस्य उद्देश्यानि तो सामान्यतः चत्वारि भवन्ति। चत्वारि वा ते केवलं द्वयमेव भवितुम् अर्हति। एवं यथा एकं भवति यत् तथ्यान्वेषणं, यत् यत् तथ्यमस्ति तस्य अन्वेषणं, पुनश्च यत् तथ्यमस्ति तस्य अन्वाख्यानम्। अर्थात् पूर्वं कदाचित् यथा मनसः विषये वेदेषु स्थितम् अस्ति, एतद् केवलम् आख्यानं करणीयम्। तो एषः विषयः शोधस्य भवति। पुनः भवति यत् अन्वेषणं, यथा आसीत् एषः यथा काव्यशास्त्रे आनन्दवर्धनः, तो ध्वनिविषयकं किमपि नूतनं तत्त्वं सः प्रतिपादितवान्। तो एवं कृत्वा एकं तु भवति एतद् तथ्यान्वेषणम्, अन्य यत्किमपि अस्ति, यथा कश्चन वदति यत् रसः अस्ति, कश्चन वदति रीतिः अस्ति, एतत् तथ्यानाम् अन्वेषणम् अस्ति, यत् काव्यस्य आत्मतत्त्वं किम् अस्ति। तो अत्र साहित्यक्षेत्रे एतस्मिन् विषये बहु कार्यं जातं, यत् नूतनानां तथ्यानाम् अन्वेषणं। विषयः एकः एव अस्ति, आत्मतत्त्वं किम् अस्ति तस्य, तत्र नूतनानां तथ्यानाम् अन्वेषणं। पुनः भवति एवमेव एतत् सर्व कठिनं कार्यं भवति, अत्र तु ऋषिप्रज्ञा अपेक्षिता। अत एव वयं प्रतिदिनम् एतं वदामः, यां मेधां देवगणाः पितरश्च उपासते तया मामद्य मेधया मेधाविनं कुरु। तो शोधार्थिनं कृते तु एषा एव मन्त्रः अस्ति। एतदेव उद्देश्यं कि यया मेधया ते सर्वे मेधावन्तः जाताः, सा मेधा एव अस्माकं कृते परम्परया या आगता अस्ति, सा एव मम कृते अपि भवतु। अतएव अस्माकम् अजस्र ज्ञानपरम्परा अस्ति। तया यदि ज्ञानपरम्परा वयं संयुक्ता भवामः चेत् पुनः वयं यदि तथ्यान्वेषणं यदि कर्तुं कदाचित् न शक्ताः, किन्तु तथ्य अन्वाख्यानं कर्तुं शक्नुमः। ऋषीणां यानि तथ्यानि सन्ति तानि वयं तेषाम् अन्वेषणं कर्तुं शक्नुमः। एतद् उद्देश्यद्वयं भवति। पुनः अत्र अनिवार्यं किं भवति, तो अनिवार्यं भवति, शोधस्य कृते अनिवार्यं भवति मौलिकता भवतु। सर्वप्रथमं मौलिकता, या अद्य न दृश्यते वा कठिनापि अस्ति। भाई मूलं कुतः आनेयं, मूलः आनेयं, ततः तस्य भावः मौलिकं भवति, तस्यापि भावः मौलिकता। तो मूलमेव न प्राप्तं भवति कि कुतः मूलत्वं प्राप्नुमः, एवं नास्ति। योऽपि शोधछात्रः भवति स एतद् न इच्छति यत् अहं पिष्टस्य पेषणं करवाणि, यत् जो भी पिसा हुआ है उसको फिर दोबारा से पीसूं, जैसे आटा पिसा हुआ आया उसे चक्की में फिर डाल के पीसूं। हर एक व्यक्ति का ये इच्छा होती है, किंतु अब उसे कुछ नहीं मिलता तो उसे तो पिसा हुआ दिखाना है, तो वो क्या करता है, पिसा हुए को चक्की में फिर दोबारा डाल देता है, फिर एक नए ग्रंथ के रूप में, और उसको ले आता है। तो कई बार वो दरदरा सा होता है, वो कहता है चल दरदरा सा है, मैं इसको बहुत बारीक करके दिखा रहा हूँ। तो ऐसा कुछ उद्देश्य हो जाते हैं जी। तो ऐसा बहुत कुछ रहता है, किंतु सबकी इच्छा तो होती है कि मौलिक कार्य हो, कुछ मुझे साबुतदाने मिले कि जिनको मैं जो है पीस करके समाज के उपयोगी बना सकूं, समाज को दिखा सकूं। किंतु समस्या वही होती है कि मूलं कुतः आनेयम्, और मम विषयः एषः एव अस्ति यत् मूलं कुतः आनेयम्, एतस्मिन् विषये किं किं भवितुम् अर्हति वा, कः कः प्रयासः करणीयः। यतोहि मूलं तु तत्र ये कुतः अन्वेषणीयम् इति समस्या अस्ति एव। तो मौलिकता, अन्यच्च प्रतिपादनस्य सौष्ठवम्। कदाचित् कश्चन अस्ति सः मौलिकतां तु प्राप्त भवति, यथा अस्माकं भारतीयक्षेत्रे भवति यत् मौलिकता तु भवति केषुचित् शोधपत्रेषु वा शोधप्रबन्धेषु, किन्तु ते प्रतिपादनं सम्यक् न कुर्वन्ति। वैदेशिकानाम् एषा काचित् दृष्टि उत्तमा भवति। ये उनके पास एक अच्छी सी एक पद्धति उन्होंने विकसित करी है कि कैसे हम विषय को प्रतिपादित कर सकते हैं, और इसीलिए उनका सब क्षेत्रों में, हम किसी भी क्षेत्र में देखें तो हमें विदेशी विद्वानों का नाम लेना अनिवार्य हो जाता है। जैसे भाषा विज्ञान का एक क्षेत्र लें तो उन्होंने भाषा की उत्पत्ति, भाषा के विकास, उस पर विस्तृतम लिखितम, जबकि हमारे काव्य प्रकाश, ये वाक्यपदीय में, अन्य काव्य प्रकाश, ये काव्य के ग्रंथों में भाषा के विषय में, मीमांसा ग्रंथों में बहुत सारा लिखा है, किंतु उतना विवेचनात्मक नहीं भवति अस्माकं पार्श्वे।
हमारे सामने वो विवेचनात्मक पद्धति वो नहीं है, किंतु आज शोध के समय एषः विषयः अपेक्षितः भवति यत् प्रतिपादनस्य सौष्ठवं भवतु। तत्र भाषा सौष्ठवं तु भवति एव, किन्तु प्रतिपादन सौष्ठवं तु संस्कृतक्षेत्रे सौष्ठवं अनिवार्यं भवति, किन्तु आत्मतत्त्वं तु अस्ति प्रतिपादन सौष्ठवं। यतोहि निबन्धस्य प्रतिपादनं कीदृशम् अस्ति। एवं कृत्वा अत्र वो द्वौ आवश्यकौ तत्त्वौ द्वे आवश्यके तत्त्वे अन्यच्च द्वौ उद्देश्यद्वयम् उद्देश्यद्वयं तथ्यान्वेषणम् अन्य तथ्य अन्वाख्यानम् इति विषयद्वयं भवति। पुनश्च तत्र अनुसन्धानप्रकाराः ये भवन्ति, तो अनुसन्धानप्रकारेषु तत्र भवति अनुसन्धेय विषयाः के सन्ति। तो अनुसन्धेय विषयाः तत्र अस्माकं संस्कृतक्षेत्रे यदि वयं चर्चां कुर्मः चेत् सर्वप्रथमं व्याकरणं, पुनः वैदिक साहित्यं, लौकिक साहित्यं, दर्शन साहित्यं, धर्मशास्त्र, कर्मकाण्ड, ज्योतिषशास्त्रम् एते, अन्यच्च पुनः काव्यं। यत् काव्यक्षेत्रे काव्यशास्त्रम् एकम्, अन्य काव्यम् इति द्वितीयं, काव्यसाहित्यम् इति यद् वदामः तत्, तो द्वयमपि एतद् भवति। तो एवम् एते अनुसन्धेय विषयाः भवन्ति। पुनः अनुसन्धानप्रकाराः भवन्ति। तत्र वैदेशिकपद्धतिः अस्ति, सर्वेक्षणपद्धतिः। अस्मासु एषा उत्तमा न गणिता भवति। तत् सर्वेक्षणपद्धतिः तु अत्र संस्कृतक्षेत्रे किन्तु करणीया स्यात्। और अहं तु भाषाक्षेत्रस्य अस्मि, अतः अहं तु एतत् चिन्तयामि। अत्र अस्माकं कृते बहव्यः न्यूनताः सन्ति। यथा अद्य भारते यथा एतद् संस्कृतस्य सम्भाषकाः कियन्तः सन्ति, संस्कृतसम्भाषणशीलाः कियन्तः सन्ति, एतत् शोधविषयाः भवन्ति। पुनः संस्कृतस्य समर्थकाः के सन्ति, पुनः संस्कृतस्य रुचिमन्तः कति सन्ति। एतत् सर्वं सर्वेक्षणपद्धतिद्वारा, ग्राफ् द्वारा एतत् निर्मापितमस्ति। समाजक्षेत्रे, समाजशास्त्रक्षेत्रे एतत् बहु प्रथितं कार्यं, किन्तु संस्कृतक्षेत्रे एतद् स्यात् चेत् अस्माकं पार्श्वे बहवः अभिलेखाः उपयुक्ता भवेयुः। आज पूरे भारत में संस्कृत के प्रति कोटि कोटि लोगों की श्रद्धा है, किंतु हमारे पास जो अभिलेख नहीं है। हम नहीं बता सकते कितने लोग जो है आज संस्कृत को चाहते हैं। बहुत सारे व्यक्ति हैं जो कहते हैं आप उनसे चर्चा कुर्वन्तु, चर्चा करिए, तो वो कहेंगे कि जी मुझे संस्कृत तो पढ़नी है जी, मैं बचपन पे नहीं पढ़ पाया, मुझे अब पढ़ने की इच्छा है। 20 साल का, 30 साल का, 40 साल का, 50 साल का, 60 साल का, 70 साल का, 80 साल का भी कहता है जी मुझे संस्कृत पढ़ने की बहुत अभिलाषा है, किंतु हमारे पास वो डेटा नहीं है। डेटा नहीं है तो जो संस्थाएं काम कर रही हैं, उन संस्थाओं का लाभ जो है समाज में उतना नहीं हो पाता, क्योंकि हम बता नहीं पाते हैं। तो एतत् सर्वेक्षण पद्धति यत् अस्ति, तत्र समाजशास्त्र क्षेत्रे यत् कार्यमस्ति तद् अस्माकं संस्कृत क्षेत्रेपि स्यात्। अब प्रोफेसर महोदय, रणवीर महोदय एतद् विषय अधिकं जानन्ति कि हम लोग जो है इन विषयों को शोध में पास करा सकते हैं कि नहीं। समाज शास्त्र में तो हम पास करा लेते हैं, किंतु संस्कृत क्षेत्र में हो सकता है भाई इसमें क्या शोध होगा। हमारे विद्वान कहेंगे कि भाई इसमें क्या शोध हो सकता है, ये तो शोध का विषय ही नहीं है, इसमें क्या आप ढूंढ के लाएंगे। भाई लोग पढ़ना चाहते हैं, आपने क्या ग्राफ बना के क्या कर लिया। किंतु विश्व में देखिए कि सबसे ज्यादा शोध जो है वो सर्वेक्षणात्मक होता है। और सर्वेक्षणात्मक शोध जो है वो रुझान बताता है, अभिरुचि कितनी है किसी। अच्छा, फिर ये लोग तो उसका दुरुपयोग भी करते हैं इन शोधों को कर करके। जैसे अब आप देखिए चाय कंपनियां जो हैं, चाय से होने वाले लाभ जो है वो सर्वेक्षणात्मक दिखाते हैं कि इनसे स्फूर्ति आती है। वो ये नहीं बताते इससे होने वाले नुकसान क्या है। कॉफी से क्या होता है जी, कॉफी से जो है बहुत ज्यादा जो है आपको यदि पढ़ने का है, आपको बहुत ज्यादा चिंतन करना है, वो करना है, तो कॉफी जो है उसके कैफीन होता है, किंतु ये नहीं बताते कैफीन एक नशा है। क्योंकि वो जो है एक व्यावसायिक पद्धति है, उस सर्वेक्षण के आधार पे वो अपना तथ्य निकालते रहते हैं, थोड़ा बहुत वैज्ञानिक तथ्य, थोड़ा बहुत सर्वेक्षणात्मक तथ्य। तो अस्माकं संस्कृत क्षेत्रे एतद् अहं चिन्तयामि अधुना उपेक्षितं क्षेत्रमस्ति, ये होना चाहिए। किंतु अब विद्वानों में ये एक कठिन विषय है कि वो इसको पास कैसे करेंगे। सर्वेक्षणात्मक पद्धति हमारे यहाँ प्रचलन में नहीं है, तो वो कैसे पास करेंगे इस विषय को कि ये भाई शोध का विषय हो भी सकता है कि नहीं हो सकता है। क्योंकि इसमें याम मेधाम देवगणः तो नहीं है, कोई मेधा का तो हम अनुवर्तन नहीं कर रहे हैं, किंतु आधुनिक दृष्टि में एतद् अनिवार्यं भवति। पुनश्च शास्त्रीय पद्धति अस्ति एव, यत्र अस्माकं भवन्त्यः शोधा भवन्ति एव, काव्यशास्त्रीयं भवति, समाजशास्त्रीयं भवति, भाषावैज्ञानिकं भवति, एतत् सर्वं मनोवैज्ञानिकं भवति। पुनः एका भवति समस्यामूलक पद्धति, पुनः तुलनात्मक पद्धति। समस्यामूलक पद्धति अस्माकं संस्कृत क्षेत्रे न्यूना अस्ति, अस्माकम् अधिकतरा तो प्रचलिता या पद्धति अस्ति सा अस्ति तुलनात्मक पद्धति। सरला भवति, एकं गृहीतम्, एकं व्याकरणशास्त्रं गृहीतं, द्वितीयं व्याकरणशास्त्रं गृहीतम्, अत्र समासते सूत्रे तेन किं लिखितं, तेन किं लिखितम् इति। सत्यमेव तस्य लाभः तु अस्ति यत् द्वयोः ग्रन्थयोः सारतत्त्वं किम् अस्ति इति स्पष्टं भवति।
किन्तु समस्यामूलक यदि पद्धतिं वयं स्वीकुर्मः चेत् तेन अधिकाः लाभाः भवितुम् अर्हन्ति। तो एतद् विषयचयने एषः विषयः अपि द्रष्टव्यः स्यात् यत् अस्माकम् एताः समस्यामूलकपद्धतयः अपि भवेयुः, अन्यत् सर्वेक्षणपद्धतयः भवेयुः। अस्माकं पद्धतिद्वयं तु चलति, काव्य अध्ययनपद्धतिः, शास्त्रीयपद्धतिः, अन्यच्च तुलनात्मकपद्धतिः। तो अधुना यत् अस्ति अस्माकं एतद् विषयचयनं कथं करणीयम्। तो अस्मिन् विषये तु बहु जटिलम् एतत् कार्यम्, और योऽपि शोधछात्रः भवति, ह्यः विपिन महोदयेन सह चर्चेन आसम् कि योऽपि छात्रः भवति यदि भवान् तेन सह मिलतु, प्रारम्भिकछात्रः च एतदेव वदति जी किमपि विषयं ददातु। तो सः तथैव अस्ति कि यात्री तु अस्ति, सः स्वस्कन्धे स्वकीयं वस्त्रं, स्वकीयं सर्वं यात्रापथ्यवस्तूनि स्थापितवान्, किन्तु कुत्र गन्तव्यम् इति न जानाति। सः अस्मान् पृच्छति कुत्र गच्छानि। तो तथा हास्यास्पदम् अद्य जातम् अस्ति, यतोहि अध्ययन विषये, अध्ययन समये तस्य रुचिः तादृशी अस्माभिः निर्मिता न भवति। एतद् अध्यापकानां दायित्वं भवति यत् ते तत् समये एव तेषाम् अभिरुचिं जनयेयुः। अद्यत्वे तु एषः विषयः आगतः, यदा एषा राष्ट्रीयशिक्षानीतिः तत्र चतुर्वार्षिकं यत् आगतम् अस्ति, एतद् स्नातकोत्तर 4 वर्ष की जो MA है, तो उसमें चौथा साल जो है वो शोध के लिए ही है कि आप इस समय शोध की अपनी जिज्ञासा स्पष्ट करिए, अपना क्षेत्र देखिए, कहाँ आपकी सामर्थ्य है, कहाँ आप क्या कर सकते हैं। जो चौथा साल है वो उसी में लगाएं। तो ऐसा करके जो है वो है ये नहीं, मैं गलत बोल गया, जो स्नातक वाला जो 4 साल का है, 3 साल का स्नातक, चौथा साल जो है शोध स्नातक। तो शोध के समय आप BA स्तर पे ही प्रारंभ हो जाएं, स्नातक स्तर पे प्रारंभ स्यात्। तो तदैव तस्य अंत समय तद् न भवति कि सः यात्री तु अस्ति किन्तु कुत्र गन्तव्यम् इति न जानाति। तो एषा समस्या अत एव आगता यत् किं भवति, सर्वे वदन्ति हाँ भवान् पठितवान्, PhD करोतु। किं करोति अद्य, किमपि न, PhD करोतु। तो वयं तं यात्रिणं तो स्वीकुर्मः, किन्तु यात्रायाः उद्देश्यं स न जानाति यत् मया किं करणीयम्। तो अतः तत्र जटिलं कार्यमस्ति, किन्तु अधुना एषा या नूतना शिक्षा राष्ट्रीयशिक्षानीतिः आगता अस्ति, तत्र अस्मिन् महान् अभिनिवेशः कृतः अस्ति, महान् प्रयत्नः तत्र कृतः अस्ति। तो अस्माभिः अपि तत्र किञ्चित् सावधानै भाव्यं यत् छात्रः यदा पठन् भवति, स्नातकस्तरे यदा पठन् भवति, तदैव तस्य अभिरुचिः स्पष्टा स्यात् कि सः कुत्र शोधकार्ये गन्तुम् इच्छति अथवा शोधकार्ये गन्तुं न इच्छति। यदि शोधकार्ये गन्तुं न इच्छति चेत् सः TGT PGT इति अध्यापकविधौ भवेत्, यदि शोधकार्यं कर्तुम् इच्छति चेत् अग्रे गच्छेत्। तो एवं कृत्वा अत्र चतुर्वार्षिक स्नातक पद्धति, अत्र चतुर्वार्षिक स्नातक पद्धति आगता अस्ति। तेन अच्छा पुनः च 5मे वर्षे सः स्नातक स्तरेपि शोधकर्मणि एव प्रवृत्तः भवति। तदा सः उपाधि समये एतद् न प्रक्षति यत् मया जी कुत्र गन्तव्यम्, अहं यात्री तु अस्मि किन्तु कुत्र गन्तव्यम् इति अहं न जानामि इति न भविष्यति। तो यतोहि कार्यं तु जटिलं, शोधः करणीयः, कस्मिन् विषये शोधः करणीयः, कस्मिन् विषये न करणीयः इति किञ्चित् अस्ति। एक क्षणं जी। तो अस्मिन् विषये एतत् जटिलं कार्यमस्ति, किन्तु अधुना तु करणीयं तु अस्ति एव। तो अत्र किमस्ति, सर्वप्रथमं तु एतद् द्रष्टव्यं मम अभिरुचिः कुत्र अस्ति। मम यः शोधछात्रः अस्ति तस्य अभिरुचिः कुत्र अस्ति, सः किं कुत्र तस्य रुचिः अस्ति। तो अभिरुचिः भवति चेत् तस्य अभिनिवेशः भवितुम् अर्हति, अर्थात् समर्पणं कर्तुं शक्नोति। स अभिनिवेशः नाम एकः दार्शनिकः विषयः अस्ति यत् अहम् एतत् कर्तुं शक्नोमि, मया एतत् कर्तव्यं। यदि एतत् भावनाद्वयं भवति चेत् तस्मिन् समर्पणं भवति। पुनः सः यथा कथञ्चित् प्रकारेण न करोति शोधकार्यं, सः तु पुनः समर्पणभावेन करोति यत् मे एतत् साधनीयं। तो एवं कृत्वा यदि तत्र अभिरुचिः भवति, पुनः अभिनिवेशः भवति। अभिनिवेशः अर्थात् एतद् मयैव साधनीयं, मयैव कर्तव्यं, मम अस्मिन् रुचिः अस्ति, मम अस्मिन् सामर्थ्यम् अस्ति, मया एतत् चितम् अस्ति। एते सर्वे विषयाः यदि तस्य अभिनिवेशः भवन्ति चेत् सः समर्पणं करोति। यदि समर्पणं करोति चेत् पुनः तो सः कार्यं साधयितुं शक्नोति। तो तेन यदि तत्र विषयस्य चयनं करणीयं चेत् स्वाध्याय ज्ञानं कियत् अस्ति, अर्थात् तस्य स्वकीयं तत् यदि वयं तद् वदामः, उसका बैंक बैलेंस कितना है, उसे बिजनेस करना है तो उसके पास बैंक बैलेंस कितना है, या उसको जो है उधार में कितना मिल सकता है। और आपको पता है बैंक भी उधार उसी को देता है जिसके पास जो है पिछला उसका कुछ देने को हो। तो उसको पुस्तकालय भी उतनी ही सहायता करेंगे जितना कि जो है उसके पास जो है सामर्थ्य होगा।
तो इसलिए उसका अपना बैंक बैलेंस कितना है उसके आधार पे उसे यात्रा शुरू करनी चाहिए, उन्हीं विषयों को चुनना चाहिए, उतनी दूर की यात्रा चयन करनी चाहिए जितना उसके पास अपना अध्ययन का सामर्थ्यम अस्ति। यदि सामर्थ्यम अस्ति स्वाध्याय ज्ञानम कियत् अस्ति एतद् यदि सह जानाति चेत सह पुनः एवं विषयम न स्वीकरिष्यति, कि उसने स्वीकार कर लिया, एक साल बाद कहता है जी मुझे तो विषय बदलना है। विभागाध्यक्ष महोदय एतम बहु अनुभविनः स्युः, 1 साल 1.5 साल काम कराया, फिर वो कहता है जी मेरा तो विषय, मुझे पुस्तकें नहीं मिल रही है इसमें, तो जी इसमें कुछ ऐसा नहीं हो रहा है। और कई बार तो ऐसा होता है कि वहां पर जो है ये वो कहता है जी मेरा शोध अध्यापक, ये शोध निदेशक ही अच्छा नहीं, मुझे तो इसी को बदलना है। किमर्थम यतो हि सह तस्य बैंक बैलेंस तावत न भवति यावत तेन यात्रा स्वीकृता भवति, और उसको जो है फिर उतना क्रेडिट मिल नहीं पाता है, कुछ हो नहीं पाता है। अस्तु, अन्यच्च विषय से सौलभ्यता कितनी है उसका जो है, यदि वो कोई काम करना चाहता है, पांडुलिपियों पे काम करना चाहता है, तो उसमें सौलभ्य कियतम अस्ति, कियत् सौलभ्यता अस्ति। पुनः योग्य निर्दर्शनम, मम कालः ये समाप्तः इति अस्ति, मया यावत् आसीत् वक्तुं तो किञ्चित् इतोपि आसीत्, मया विषयः न आरब्धः एव, किन्तु समयस्य कालस्य काचित् सीमा, तो अतः एषः विषयः तो नैरन्तर्येण अस्ति, केवलं विषयचयने यदि शोधार्थी अस्ति तेन एषः विषयः एव द्रष्टव्यः अस्ति, तस्य अभिरुचिः कियती अस्ति, पुनश्च तस्य स्वाध्याय ज्ञानम कियत् अस्ति, जिसको मैं आज की भाषा में कहूँ बैंक बैलेंस कितना है, कि उसे यात्रा करनी है तो कितने उसके पॉकेट में मनी है कि वो आगे जा सकता है, क्योंकि उसे यात्रा तो अपने ही पैसे से करनी पड़ेगी, दूसरे के पैसे से ऋण भी उतना ही मिलेगा जितना वो चुका सकेगा, उससे ज्यादा का ऋण कोई नहीं देगा। और ज्ञान क्षेत्र में कोई जो है बैंक करप्ट होना नहीं चाहता, कोई भी ऐसा नहीं है, कोई शोध निदेशक ऐसा नहीं होना चाहता कि वो शोध का विषय दे दे और फिर उससे हो ही नहीं। तो अतः एषः विषयः भवति कि स्वाध्याय ज्ञानं कियत् अस्ति, पुनः तत्र विषयस्य सौलभ्यता कियती अस्ति, पुनः योग्य निदर्शनं, योग्य निदेशकः तेन चेतव्यः भवति, तत्तु चिन्वन्ति एव, तत्र तु नास्ति समस्या, सर्वे योग्याः भवन्ति, अलं सः स्वविषयानुसारं यदि चिनोति चेत् उत्तमतया सः विषयस्य चयनं कर्तुं शक्नोति। किन्तु पुनरपि एतद् अधुना तो यदा नूतना एषा राष्ट्रीय शिक्षा नीति, तदा तब तो हो सकता है कुछ ये समस्या में परिवर्तन आए, किंतु आज तो सबसे बड़ी समस्या है, और हमारे लिए भी बहुत बड़ी समस्या है कि हम शोध छात्रों को विषय कौन सा दें। हम उनको यही बातें कहते हैं, भाई देखो पहले आप अपने को देखो, आपकी रुचि कहाँ है, क्या कर सकते हैं, साहित्य में कर सकते हैं, व्याकरण में कर सकते हैं, वेद में, फिर आपके पास ज्ञान कितना है। वो कहता है जी मैं वेद में करूंगा। मैंने कहा वेद देखे हैं? हाँ जी देखे तो हैं। पढ़े कितने हैं? कि जी वो मैंने ऋक्सूक संग्रह पढ़ा था। मैंने और कोई उसका ग्रंथ पढ़ा हो, भगवत दत्त जी का वैदिक वांग्मय का इतिहास या कोई ऐसा कुछ पढ़ा हो जिससे आपको लगे कुछ? उन्होंने कहा नहीं वो तो सुना ही नहीं जी, होता क्या, भगवत दत्त जी ने क्या लिख लिया। मैंने कहा फिर वेद में क्या करेंगे? नहीं अच्छा जी वेद में नहीं, फिर मैं जी काव्य में करूंगा। मैंने कहा अच्छा काव्य में करेंगे, ठीक है बहुत बढ़िया। तो फिर आपका जो है काव्य शास्त्र में आपने क्या पढ़ा है? कि जी काव्य प्रकाश परीक्षा में था। मैंने कहा उसको अलग से भी पढ़ा, कभी विद्वान किसी गुरु मुख से या किसी से कुछ तथ्य? उन्होंने कहा नहीं वो तो नहीं किया। तो एवं ऐसा विषमा परिस्थितयः भवन्ति, पुनरपि कार्यं तु चालनीयमेव, तो एतानि जटिलाः समस्याः सन्ति, कठिनं कार्यमस्ति। पुनरपि विषय चयनं यदि सम्यक् भवति चेत तस्य गतिः सम्यक् भवति और उत्तम विषय हो जाता है। मैं अपना ही अनुभव बताऊं कि मैंने जो है पर्यावरण का विषय ले लिया, विपिन जी तो जानते हैं, मैंने पर्यावरण का विषय ले लिया, किया आधुनिक पर्यावरण विज्ञान और वैदिक चिंतन, अब जोश जोश में ले लिया। अच्छा जी, अब पर्यावरण पे हम गुरुकुल के पढ़े हुए प्रभात आश्रम से, तो तत्र तदपि नासीत की पर्यावरण, तो पहले मैंने 3 साल तो पर्यावरण जो आधुनिक नाम से था, जिसको पर्यावरण क्योंकि नया विषय नाम से है, पर्यावरण क्या है, प्रदूषण क्या है, तो वो सब अध्ययन किया, तब जाके 5वें साल अंतिम दिन में समाप्त कर पाया। किंतु जो आपके ही वहां के कुरुक्षेत्र विश्वविद्यालय के थे भीम सिंह जी, उन्होंने कहा था अच्छा काम हुआ है, और उन्होंने मेरी पुस्तक जी थी वो लौटाई भी नहीं थी, तो मुझे लगता है मैं उसके लिए मानता हूँ अच्छा हुआ होगा, पता नहीं विद्वांस है वो जानती। किंतु कार्य मोपि तथैव आसीत् कि बैंक बैलेंस कम था और मैंने ज्यादा उसमें लोन उठा लिया था, किंतु फिर भी मैंने लोन चुकाया, ऐसा जनः वदन्ति। तो एवं भवति कि यदि कस्यचित् पार्श्वे सामर्थ्यम् अस्ति चेत् सः तथा कार्यं कुर्यात्, यतो हि कार्यं तेतत् जटिलं भवति। तो अस्तु, एतत् कृत्वा अहं विरमामि। शोधछात्राः एतत् शृण्वन्तः स्युः, लाभार्थिनः स्युः, यत् यावत् अस्माकं पार्श्वे यत्र अभिरुचिः अस्ति तत्र पुनः अभिनिवेशः करणीयः, सर्वात्मना अभिनिवेशः, कि अहम् एतत् कर्तुं शक्नोमि, तदा कार्यसिद्धिः भवति और राष्ट्रस्य तत्र विकासाय किञ्चित् भवति, मानवस्य विकासाय भवति और राष्ट्रस्य श्रेयस्करं किञ्चित् कार्यं भवति इति कृत्वा अहं विरमामि। सर्वेषां कृते कृतज्ञतां समर्पयामि। नमो नमः। धन्यवादाः महोदयः। भवद्भिः सम्यक् रूपेण
एकैकशः बिन्दुक्रमेण विषयवस्तु प्रतिपादनं विहितं केन प्रकारेण शोधचयनं भवेत् तत्र नैषधीयचरितस्य पद्यं स्मरामि अधीतिबोधाचरणप्रचारणैः एकैकशः कथं ज्ञानं भवेत् कथं तस्य बोधो भवेत् कथम् आचरणे भवेत् यतोहि मया दृष्टम् अस्ति पूर्वं तत्र यदा अहं हिमाचले आसं भवन्तः तस्मिन् समये नैनादेवी इत्यत्र आसीत् भवन्तः आसन् तत्र संस्कृतविश्वं नाम्ना केन प्रकारेण भवद्भिः संस्कृतप्रचारप्रसारकार्यं कृतवन्तः भवन्तः अपि च सम्प्रति अपि प्रचलन्ती एव अस्ति इयं शाला तत्र संस्कृतविश्वं नाम्ना तो भवन्तः सम्यक् रूपेण प्रतिपादितम् एतस्मात् कारणात् अहं विभागपक्षतः कार्तज्ञं विवरणे